ॐ समिदसि समिदिति सम्म इत असि सूर्यः सूर्यस्त्वा त्वा पुरस्तात् पुरस्तात् पातु पातु कस्याः कस्याश्चित् चिदविशस्त्यै अविशस्त्यै सविदुः अविशस्त्यात्यविशस्त्यै सविदुर्बाहु बाहुस्थः बाहु इति बाहुस्थ ऊर्णं रदसम् ऊर्णं रदसन्त्वा ऊर्णं रदसमित्यूर्णं त्वा स्त्रीणामि स्त्रीणामि स्वासस्थं स्वासस्थं देवेभ्यः स्वासस्थमिति सु आसस्थं देवेभ्य आत्वा आत्वा त्वावशवः वशवो रुद्राः रुद्रा आदित्याः आदित्याः सदन्तु सदन्त्विति सदन्तु घृताच्यसि असि जुहुः जुहुर्नाम्ना नाम्ना सा सेदम् इदं प्रियेण प्रियेण धाम्ना धाम्ना प्रियं प्रियज्ञो सदः सद आसीद आसीद सीदोपभृत उपभृद्ध्रुव उपभृदित्युपभृत ध्रुवा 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 असदन् असदन् रेतस्य रेतस्य जोनौ जोनौ ता ता विष्णो विष्णो पाहि विष्णो इति विष्णो पाहि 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 जज्ञं जज्ञं पाहि पाहि जज्ञपतिं जज्ञपतिं पाहि जज्ञपतिमिति यज्ञपतिं पाहि मां जज्ञन्यं जज्ञन्यमिति यज्ञन्यं हरिः ओम्।